మాతృదేవోభవ పితృదేవోభవ ఆచార్యదేవోభవ అఖండ మండలాకారం వ్యాప్త్యేన చరాచరం తత్పదం దర్శితం ఏన తస్మై గురవే నమ దీని భావం సమస్త విశ్వమంతటా కదిలే మరియు కదలకుండా ఉన్న ప్రతి ఒక్క దానిలో వ్యాపించి ఉన్న ఆ బ్రహ్మతత్వాన్ని నాకు చూపించిన గురువుకు నమస్కరిస్తున్నాను ఈ గురు పూర్ణిమ పర్వదినమున శ్రీ ఆదిశంకరాచార్య విరచిత అత్యంత మహిమాన్వితమైన శ్రీ గురుపాదుక స్తోత్రం మీకోసం అని సముద్రతారౌకాయితా గురు భక్ स्थिदाभ्यां वैराग्यसाम्राज्यदपूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्यां नमो नमः श्री गुरुपादुकाभ्यां कवित्ववाराशिनिशाकराभ्याम् दौर्भाग्यदावां बुदमानिकाभ्यां दूरीकृतानं रविपत्ततिभ्याम् नमो नमः श्री नमो नमः श्री गुरुपादुकाभ्यां श्रीपतितां समीयुः कदाचिदप्यासुदरिद्रवर्याः मूकाश्रवाचस्पतितां हिताभ्यां नमो नमः श्री गुरुपादुकाभ्यां नमो नमः श्री गुरुपादुकाभ्यां नालीकनिकाशपदाहृताभ्याम् नानाविमोहादिनिवारिकाभ्यां समज्जनाभीष्टततिप्रदाभ्यां नमो नमः श्री गुरुपादुकाभ्यां नमो नमः श्रीं गुरुपादुकाभ्यां गृपालिमौलिं व्रजरत्नकान्ति सरिद्विराजच्छषकन्यकाभ्यां नृपद्वताभ्यां नतलोकपुकतेः नमो नमः नमो नमः श्री गुरुपादुकाभ्यां पापान्धकारार्कपरं पत्रयाहीन्द्रखगेश्वराभ्यां जाड्याधिसंशोषणवाडनवाभ्यां नमो नमः श्री नमो नमः श्री गुरुपादुकाभ्यां शमादिषट्करपदवैभवाभ्याम् समाधिदानंव्रतदीक्षिताभ्यां रमाधवान्धिस्थिरभक्तिदाभ्यां नमो नमः श्री गुरुपादुकाभ्यां नमो नमः श्री गुरुपादुकाभ्यां स्वाच्छापराणाम् अखिलेष्टदाभ्याम् स्वाहासहायाक्षदुरन्धराभ्यां स्वान्ताच्छभावप्रदपूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्यां नमो नमः श्री का कामादिसर्पव्रजगारुडाभ्याम् विवेकवैराग्यनिधिप्रदाभ्यां बोधप्रदाभ्यां धृतमोक्षदाभ्यां नमो नमः श्री गुरुपादुकाभ्यां नमो नमः श्री गुरुपादुकाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् नमो नम श्री गुरुपादुकाभ्यां नमो नमश्री गुरुपादुकाभ्या